शिरस्तटे रत्नदीप्ति तुया विभासि चरणा भुजयोग्मीसम् अर्हन्ते मुन्नते पदे पदे मा विनमे तन्मूर्ति सोदभिषेक विधिं करेसि। अथ पौराणिक देवंदनायाम पूर्वाचार्य कमण सकुचार्थम भाव पूजा वंदना स्तव समेतम श्री पंच महागुरु भक्ति कायेश्वरगम कुरु नोवा नमुक से संस्नापयन्ति पुरहूत मुखादयष्टा सद्भाव लब्धि समय आदि निमित्त योग तत्त्वैव मोज्ज्वल धिया कुशमं क्षिपामि दिव्य पुष्पांजलि क्षिपामि। श्रीमान ललित जी ठिक्लप्ते विशदाक्षतोदयी श्री प्रस्तरे पूर्ण शशांक कल्पै श्रीवर्तके चन्द्रमसीति वार्तां सत्यापयन्ते श्रेयां लिखामि। ओम ह्रीं अर्हं श्रीकारलेखनं करोमि। पांडुशिला को स्पर्श करें। कनकाध्रीनिवं कम्रं पावनं पूर्णकारणं स्थापयामि परम पीठं जनिस्नाय भक्तिता। ओम ह्रीं श्री पीठ स्थापनं करोमि। जिसने केसर का उपयोग करे वो हाथ धो लें। आप दोनों हरि चामर सुधर पण पीठ कुंभ ताल ध्वजा तप निवारक भूषिताग्रे वर्धस नंद जय पाठ पदाभिलेभि सिंहासने जिन भवन ते माहं श्रयामि। विश्वादिषु वीरान्तान् जन्माप्तौ जिनचर्चितान् स्थापयामि अभिषेकाय भक्त्या पीठे महोत्सव। ओम ह्रीं श्री धर्तनाथ भगवान पांडुशिला पीठे सिंहासने तिष्ठ तिष्ठ तिष्ठ। हे भगवान नमोस्तु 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 भगवान। कृष्ण परिवर्य विधौ सुरेन्द्र क्षीराब्धिवारि भिरपुरयदुद्धकोम ताश्यां दृशानिव विभावयथाडय्यान् संस्थापये कुसुम चंदन भूषिताग्रान् शातकुंभ्ये कुंभोधान् क्षीराब्धिस्तुय पूरितान् स्थापयामि जिनस्नाने चंदनादिषु चर्चितान्। ओम ह्रीं चतुष्कोणेषु चतुष्कलश स्थापनं करोमि। अर्घ लें आप लोग सब खड़े जो अर्घ ले लो। आनंद निरभर शोरे परमादिगानै उवादित्रे पूरे जय शब्दकला प्रशस्तै उद्गीयमाने जगति पति कीर्ति मेनां पीठस्थलीं वसुविधार चर्योल्लसामि। ओम ह्रीं सिद्धिताय जिनाय अर्घम निर्पामिति स्वाहा। श्रीमान ललित जी राहुल वंदे निगड़ैरपि हीन तप्त यत्वापि भक्ति वशदा परमादिदेव त्वं कल्मष गणोन्मथिनाय देव शुद्धोदकी रभिनयामि महाभिषेकम्। ओम ह्रीं श्रीं क्लीं ऐं अर्हं वं मं हं शं तं पं बं बं मं पं झं झं झीं झीं छीं छीं द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमरते भगवते श्रीमते पवित्र तलजनचति स्वाहा। तीर्थोत्तम भवै नीरै क्षीरवादिरूपकै स्नप्यामि सुजन्माप्तान् जनान् सर्वार्थ सिद्धितान्। ओम ह्रीं श्री विश्वादि वीरांतान् जल निस्नापमिति स्वाहा। ओम ह्रीं श्री विश्वादि वीरांतान् जल निस्नापमिति स्वाहा। ओम ह्रीं श्री विश्वादि वीरांतान् जल निस्नापमिति स्वाहा। सकल भुवननाथम तव जनेन्द्रम सुरेन्द्रै रविष्माप्तम स्नातकम स्नाप्या यद विश्वारामिन्द्र प्रधातु भुक्ति सन्मुक्ति लक्ष्मी ओम ह्रीं श्री विश्वादि वीरांतान जल स्नापमिति स्वा ओम ह्रीं श्री विश्वादि वीरांतान जल स्नापमिति स्वा ओम ह्रीं श्री विश्वादि वीरांतान जल स्नापमिति स्वा ओम ह्रीं श्री विश्वादि वीरांतान जल स्नापमिति स्वाहा। ओम ह्रीं हरं सुंदर शरीर विशेषण युक्त श्री मनुष्वतनाथ जनेन्द्राय नमः। जल स्नापमिति स्वाहा। ओम ह्रीं हरं सुगंधित वपु विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय नमः। जल स्नापमिति स्वाहा। ओम ह्रीं हरं श्वेत रहित विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय नमः। जल स्नापमिति स्वाहा। ओम ह्रीं हरं मलमूत्र रहित विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय नमः। जल स्नापमिति स्वाहा। ओम ह्रीं हरं हितमित वचन सहित विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय नमः। जल स्नापमिति स्वाहा। ओम ह्रीं हरं अतुलबल विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय नमः। जल स्नापमिति स्वाहा। ओम ह्रीं हरं श्वेत रक्त विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय नमः। जल स्नापमिति स्वाहा। ओम ह्रीं हरं अष्टाधिक सहस्र लक्षण विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय नमः। जल स्नापमिति स्वाहा। ओम ह्रीं हरं समचतुर्थ संस्थान विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय नमः। जल स्नापमिति स्वाहा। ओम ह्रीं हरं वज्र विषम नारद सहनन विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय नमः। जल स्नापमिति स्वाहा। ओम ह्रीं हरं स्वेच्छिता विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय नमः। जल स्नापमिति स्वाहा। ओम ह्रीं हरं आकाश गमन विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय नमः। जल स्नापमिति स्वाहा। ओम ह्रीं हरं चतुर्मुख विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय नमः। जल स्नापमिति स्वाहा। ओम ह्रीं हरं दया दृष्टि विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय नमः। जल स्नापमिति स्वाहा। ओम ह्रीं हरं उपसर्ग रहित विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय नमः। जल स्नापमिति स्वाहा। ओम ह्रीं हरं कबलाहार रहित विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय नमः। जल स्नापमिति स्वाहा। ओम ह्रीं हरं संपूर्ण कला विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय नमः। जल स्नापमिति स्वाहा। ओम ह्रीं हरं नक्केश वृद्धि रहित विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय नमः। जल स्नापमिति स्वाहा। ओम ह्रीं हरं अपलक दृष्टि विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय नमः। जल स्नापमिति स्वाहा। ओम ह्रीं हरं छाया रहित विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय नमः। जल स्नापमिति स्वाहा। ओम ह्रीं हरं सर्व भाषा विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय जल नमः। स्नापमिति स्वाहा। ओम ह्रीं हरं मैत्री भाव विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय जल नमः। स्नापमिति स्वाहा। ओम ह्रीं हरं दिशा निर्मलता विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय नमः। जल स्नापमिति स्वाहा। ओम ह्रीं हरं निर्मल आकाश विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय नमः। जल स्नापमिति स्वाहा। ओम ह्रीं हरं सर्व ऋतु फलित विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय जल नमः। स्नापमिति स्वाहा। ओम ह्रीं हरं निर्मल भूमि विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय नमः। जल स्नापमिति स्वाहा। ओम ह्रीं हरं स्वर्ण कमल विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय जल नमः। स्नापमिति स्वाहा। ओम ह्रीं हरं सुगंधित पवन विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय जल नमः। स्नापमिति स्वाहा। ओम ह्रीं हरं जयध्वनि विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय नमः। जल स्नापमिति स्वाहा। ओम ह्रीं हरं गंधोदक वृष्टि विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय नमः। जल स्नापमिति स्वाहा। ओम ह्रीं हरं कंटक भूरहित विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय नमः। जल स्नापमिति स्वाहा। ओम ह्रीं हरं पंच आश्चर्य विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय नमः। जल स्नापमिति स्वाहा। ओम ह्रीं हरं धर्म चक्र विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय नमः। जल स्नापमिति स्वाहा। ओम ह्रीं हरं अष्टमंगल विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय नमः। जल स्नापमिति स्वाहा। ओम ह्रीं हरं अशोक वृक्ष विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय जल नमः। स्नापमिति स्वाहा। ओम ह्रीं हरं सिंहासन विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय जल नमः। स्नापमिति स्वाहा। ओम ह्रीं हरं चतुष्षष्टि चामर विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय नमः। जल स्नापमिति स्वाहा। ओम ह्रीं हरं छत्रत्रय विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय जल नमः। स्नापमिति स्वाहा। ओम ह्रीं हरं दुंदुभि विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय जल नमः। स्नापमिति स्वाहा। ओम ह्रीं हरं पुष्प वृष्टि विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय जल नमः। स्नापमिति स्वाहा। ओम ह्रीं हरं भामंडल विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय जल नमः। स्नापमिति स्वाहा। ओम ह्रीं हरं दिव्य ध्वनि विशेषण युक्त श्री मनुष्य ज्ञान विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय जल स्नापमिति नमः। स्वाहा। ओम ह्रीं अनंत दर्शन विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय जल स्नापमिति नमः। स्वाहा। ओम ह्रीं अनंत सुख विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय जल नमः। स्नापमिति स्वाहा। ओम ह्रीं अनंत बल विशेषण युक्त श्री मुनीश्वतनाथ जनेन्द्राय जल नमः। स्नापमिति स्वाहा। ओम ह्रीं अवधि ज्ञान बुद्धि श्री मुनीश्वतनाथ जनेन्द्राय जल नमः। स्नापमिति स्वाहा। ओम ह्रीं हरं मन पर ज्ञान बुद्धि युक्त युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम कोष्ठ बुद्धिरिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम पदानुषाणि बुद्धिरिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम सभिन्न स्रोतत्व बुद्धिरिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम दूरस्वादित्य बुद्धिरिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम दूरस्पर्शत्व बुद्धिरिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम दूरघ्राणत्व बुद्धिरिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम दूरदर्शित्व बुद्धिरिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम दूरश्रवणत्व बुद्धिरिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। बेटे को यहाँ कर लो, आप उस तरफ हो जाओ। मरम 10 पूर्वित बुद्धिरिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम 14 पूर्वित बुद्धिरिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम अष्टांग महानिमित्त बुद्धिरिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम प्रज्ञा श्रवणत्व बुद्धिरिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम प्रतीक बुद्धिरिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम बादित्य बुद्धिरिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अणिमा विक्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं महिमा विक्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम लघिमा विक्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं गरिमा विक्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम प्राप्ति विक्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम पराक्रम विक्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम ईसत्व विक्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम भाष्यत्व विक्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अप्रतिघात विक्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अंतर्ध्यान विक्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम कामरूप विक्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम नवस्थलगामीचारण क्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम जलचारण क्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम जंघाचारण क्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम फल पुष्पत्र चारण क्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम अग्निधूम चारण क्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम मेघधाराचारण क्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम तंतु चारण क्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम ज्योतिष चारण क्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम मरुच्चारण क्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम उग्र तपरिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम दीप्त तपरिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम तप्त तपरिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम महातपरिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम घोर तपरिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम घोर पराक्रम तपरिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम घोर ब्रह्मचर्य तपरिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम मन वचन काय त्रिलोक बलउद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम अमोर्ष औषधुद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम छैल औषधुद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम जल्लौषधुद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम मल्लौषधुद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम विप्रस औषधुद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम सर्वौषधुद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम मुख निर्विसृद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम दृष्टि निर्विसृद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम आसि विसृद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम दृष्टि विसृद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम क्षीर स्राविरसिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम मधुस्राविरसिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम अम्रस्राविरसिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम सर्पी स्राविरसिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। अंतिम दो कलश हाथ लगाएं साथ में। ओम ह्रीं मरम क्षीण महानसरिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। करो जल्दी करो। ओम ह्रीं रमक्षीण महालय ऋद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। श्रीं क्लीं ऐं अरहं वं मं हं शं तं पं वं वं मं मं हं हं शं शं तं तं पं पं झं झं झीं झीं छीं छीं द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमर्ते भगवते श्रीमते। ओम ह्रीं क्रों मम पापम खंडय खंडय जय जय दय दय पच पच पाचय पाचय। ओम नमो रम झं झीं छीं हं शा झं भं ह्रा या शा छां छीं छूं छे छै छों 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 छं छा छीं ह्रां ह्रीं ह्रूं ह्रीं ह्रौं ह्रों ह्रों ह्रं ह्रा द्रां द्रीं द्रावय द्रावय नमोरते भगवते श्रीमते ठाठ। अस्माकं भारत वर्ष में जितने आचार्य मुनि आर्का छुल्लक चुल्लिका संघ है समस्त आरोग्यार्थम श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शांतिरस्तु कांतिरस्तु कल्याणमस्तु स्वाहा। एवं अस्माकं कार्य सिद्धार्थम सर्वमार्थम श्रीमद् भगवत अरह सर्वक परमेष्टि परम पवित्राय नमो नमः। अस्माकं श्रावक श्रेष्ठ श्रीमती लीलाबाई जी जैन, श्रीमान महावीर प्रसाद जी, श्रीमती ममता जी, ललित जी, श्रीमती अमिता जी, रवि जी, स्वाति जी, राहुल जी, सलोनी जी, सारवी जी, मीरा जी, सर्वम जी, रिया जी, मयंक जी, निवान जी, समस्त हाट परिवार इंदौर निवासना पूरे परिवार सुख शांति समृद्धि आरोग्यता की मंगलमय शुभकामना पेश करते हैं। श्रावक श्रेष्ठ श्रीमान वसंती लाल जी, श्रीमती सरिता जी, प्रवीण जी, निधि जी, पंकज जी, पायल जी, अभिषेक जी, इनू जी, निभा जी, निमित्त जी, आयुषी जी, अरह जी, आरबी जी, कोठारी परिवार विजयनगर पूरे परिवार के लिए बहुत बहुत मंगलमय शुभ। श्रेष्ठ दिलीप कुमार जी, ज्योति जी, महावीर प्रसाद जी, कंचनलता जी, अशोक जी, आकाश जी, मयूर जी, आशीष जी, श्रद्धा जी, छवि जी, आशिका जी, पहाड़िया परिवार बुरहानपुर के लिए बहुत बहुत। श्रेष्ठ श्रीमान विनय जी, श्रीमती अनिता जी, श्रीमती शिखा जी, सिद्धार्थ जी, दिल्ली परिवार के लिए बहुत बहुत मंगल शुभकामना। श्रेष्ठ सतीश कुमार जी, इंदिराबेन, पुष्पेंद्र जी अध्यक्ष हैं ये गीता अहमदाबाद मंदिर के, बहुत बहुत शुभकामना। रानी जी, वेद जी, नितिन जी, शीतल जी, लबिक जी, पूर्वा जी, प्रियांशी जी, समस्त अहमदाबाद परिवार गीता अहमदाबाद गोता अहमदाबाद परिवार के शुभकामना। श्रेष्ठ प्रकाशन जी, कुसुम जी, अनुराग जी, नेहा जी, अर्णव जी, आगम जी, गोता अहमदाबाद निवासना पूरे परिवार के लिए मंगल शुभकामना। कोठारी राजेश जी, श्रीमती कल्पना जी, निमित्त जी, ईसा जी, रिंकेश जी, हिमानी जी, विमान जी, खांदू कॉलोनी निवासना पूरे परिवार शुभकामना। श्रेष्ठ श्रीमती कुमुद देवी जैन, श्रीमान विधान जी, श्रीमती सुदीप्ति जी, गाजियाबाद निवासना पूरे परिवार के लिए मंगल शुभकामना। अनूप देवी जी, पत्नी रविंद्र जी पांडे, समस्त परिवार वरुण पर जयपुर निवासना। संजीव जी नजा, ललित पुण्य वासना समस्त परिवार के लिए बहुत बहुत मंगलमय शुभकामना। कलारानी जी, देशबंधु जी, अभिनंदन जैन, आलोक जैन, वैभव जैन, समस्त परिवार रोहतक निवासना उपस्थित समस्त श्रावक संत सुधा सागर पब्लिक स्कूल गुरुकुलम का आज शुभारंभ है। आनंद संपन्न और संत सुधा सागर स्कूल ऊंचाइयों को छे इस मंगल भावना के साथ बहुत बहुत मंगलमय शुभकामना। श्री शांति भट्टारक पाद प्रसादा सद्धर्म श्रीवलायु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु सद्धर्म सशिष्य परस्वर्ग प्रसंतुना। ओम ऋषभद श्री वर्धमान पर्यंता चतुर्विंशति अरंत भगवंता सर्वज्ञ परमंगल नाम दिया समस्त शांतिहारा परिवार मित्र च सिद्धिं तन्वन्तु सद्धर्म कार्य च सिद्धिं प्रच्छन्तुना। ओम नमरते भगवते श्रीमते श्रीमत् पासितंगराय श्रीमद् रत्नातुर्वाय दिव्य तेज मूर्ताय प्रभा मंडल मंडिताय द्वादश गण सतानंद चतुष्टय सहिताय समोसरण केवल ज्ञान लक्ष्मी सुविधा अष्टदोसरेताय षट्चत्वारि गुण सहिताय परमेश्वर जी निवान जी समस्त परिवार इंदौर और परिवार के लिए मंगल शुभकामना। श्री श्री सतीश कुमार जी, इंदिराबेन जी, पुष्पेन जी अध्यक्ष, रानी जी, वेद जी, निमित्त जी, सीतल जी, लवीक जी, पूर्वाल जी, पूर्वांशी जी, समस्त परिवार गोता अहमदाबाद निवासना प्रकाशन जी, कुसुम जी, अनुराग जी, नेहा जी, अर्णव जी, आगम जी, गोता अहमदाबाद निवासना परिवार शुभकामना। श्रेष्ठी कोठारी, राजेश जी, कल्पना जी, निमित्त जी, ईसा जी, रिंकेश जी, हिमानी जी, बहन जी, खांदू कॉलोनी निवास समस्त परिवार। श्रेष्ठ श्रीमती कुमुद जी, विवान जी, सुदीप्ति जी, गाजियाबाद परिवार शुभकामना। श्रेष्ठ श्रीमती लीलाबाई जी जैन, श्रीमान महावीर प्रसाद जी, श्रीमती ममता जी, ललित जी, श्रीमान अमिता जी, रवि जी, स्वाति जी, राहुल जी, सलोनी जी, सारवी जी, मीरा जी, रिया जी, मयंक जी, निवान जी, सर्वम जी, समस्त हाटपिली इंदौर वाला परिवार के लिए बहुत बहुत मंगलमय शुभकामना। श्रावक श्रेष्ठ श्रीमान बसंती लाल जी, श्रीमती सरिता जी, प्रवीण जी, निधि जी, पंकज जी, पायल जी, अभिषेक जी, इनू जी, निभा जी, निमित्त जी, आयुषी जी, हरा जी, आरवी जी, कोठारी परिवार विजयनगर निवास श्रेष्ठ दिलीप कुमार जी, ज्योति जी, महावीर प्रसाद जी, कंचनलता जी, अशोक जी, आकाश जी, मयूर जी, आशीष जी, श्रद्धा जी, छवि जी, आशिका जी, पहाड़िया परिवार बुरहानपुर निवास श्रेष्ठ विनय जी, श्रीमती अनिता जी, श्रीमती शिखा जी, सिद्धार्थ जी, दिल्ली परिवार के लिए मंगलमय शुभकामना। श्रेष्ठी अनुप देव जी, पत्नी रवीन जी पांड्या, वरुणपुर जयपुर निवास संजीव जी नजा, ललितपुर निवासना कला रानी जी, देशबंधु जी, अभिनंदन जी, आलोक जी, वैभव जी, समस्त परिवार रोहतक निवासना, समस्त तीर्थरक्षक, समस्त गोरक्षक समस्त विधानकर्ता समस्त मंदिर निर्माणकर्ता समस्त गोसाणता समस्त स्कूल निर्माणकर्ता समस्त परिवार के लिए मंगल। जिनका जन्मदिन उनके लिए शुभकामना, जिनकी विवाह वर्षगांठ उनके लिए शुभकामना, किसी परिवार को रोगी दुखी किसी प्रकार से कष्ट में शीघ्र स्वास्थ्य की मंगल शुभकामना। जो भी टीवी और व्हाट्सएप के माध्यम से ज्ञानोदय की शांति देखते हैं समस्त परिवार के लिए बहुत बहुत मंगलमय शुभकामना। व्याधिम घिनंतो व्याधिम घिनंतो व्याधिम घिनंतो श्रीजनाभिषेकम सेवकानाम सर्व दोष रोग शोक भय पीड़ा विनाशनम भवतो। ओम नमरते भगवते प्रक्षीणा से दोषकर्मशाय दिव्य तेजमूर्तये नमः। श्री शांतिनाथाय शांतिकराय सर्व विघ्न विनाशनाय सर्वगपंत विनाशनाय सर्पर्क छत्रपद्र विनाशनाय सर्वरिष्ट शांतिकराय ओम राम ह्रीं ह्रूं रघुराय नमः। मम सर्व विघ्न शांतिं कुरु कुरु मम तुष्टिं कुरु कुरु मम पुष्टिं कुरु कुरु स्वाहा। मम कामं रति कामं वली कामं क्रोधम पापम वेरम च अग्नि बाह्य भयम सर्व शत्रु विघ्नम सर्वोपसर्गम सर्व विघ्नम सर्व राजभयम सर्व चोर दुष्टमयम सर्व शस्त्र सिंहादि भयम सर्व ग्रह भयम सर्व दोष व्याधिम कामरम च सर्व परमंत्रम सर्व आत्मघातम परघातम च सर्व रोगम कुक्षि रोगम अक्षि रोगम शिरो रोगम जर रोगम हृदय रोगम मधु रोगम can रोगम फंगस रोगम कैंसर रोगम लंपी रोगम समस्त रोगम च नरमारिम सर्व गजस्गो महिष्मारिम सर्वासधान विचतोगल पत्र पुष्प फलमारिम सर्व अष्टमारिम सर्व वैताल साकनी डाकनी भयानी सर्व वेदनियम सर्व मोहनियम सर्व आसमारिम अस्माकं श्रावक श्रेष्ठ श्रीमती लीलाबाई जी जन श्रीमान महावीर प्रशांत जी श्रीमती ममता जी ललित जी अमिता जी रवि जी स्वाति जी राहुल जी सलोनी जी सारवी जी मीरा जी समस्त रिया जी मयंक जी निवान जी समस्त सर्वम जी समस्त हटपुली इंदौर वाला परिवार के लिए बहुत बहुत शुभकामना। श्रेष्ठ सतीश कुमार जी इंदिराबेन जी पुष्पेंद्र जी रानी जी वेद जी नितिन जी शीतल जी लबिक जी पूर्वा जी प्रियांशी जी गोता अहमदाबाद निवास प्रकाशन जी कुसुम जी अनुराग जी नेहा जी अर्णव जी अगम जी समस्त परिवार के लिए बहुत बहुत मंगल शुभकामना। कोठारी राजेश जी कल्पना जी निमित्त जी ईसा जी रिंकेश जी हिमानी जी विमान जी खांदू कॉलोनी परिवार मंगलमय शुभकामना। श्रीमती कुमुद जी विमान जी सुदीप्ति जी गाजियाबाद परिवार के लिए बहुत बहुत मंगलमय शुभकामना। उपस्थित समस्त श्रावकगण समस्त शांति हरक प्रतार समस्त ज्ञानोदय परिवार मंगल शुभकामना। संत सुधा सागर पब्लिक स्कूल गुरुकुल आज शुभारंभ में बहुत बहुत मंगलमय शुभकामना। परम पूज्य व्यापक श्रमण श्री सुधा सागर महाराज के आशीर्वाद से ज्ञानोदय तीक्षित नारिली में प्रथम प्रयास है। ऐसा प्रयास जो कि बहुत बहुत मंगलकारी हो सबके लिए। अशुभ करजन दुखानी अशुभ करजन दुखानी अशुभ करजन दुखानी दुष्ट कतान मंत्र तंत्र दृष्टि मिष्टि छल छिद्र दोषान सर्व दुष्ट देव दाना भिन्न नहा सिंह दोषान सर अष्टकलीन नाग जनित विस्मयानी सर स्थावर जंगम ऋषिक सर्पादिक दोषान सर स्नेहपद दोषान पर शक्तिमाटन विद्वेषन मोहन वसीकरण दोषान ओम भी असभ्य श्री दिगंबर जन ज्ञानोदय तीक्षित नारिले सब प्रसिद्धार्थम जगत प्रसिद्धार्थम समस्त निर्वाण कानन सन्नत संपन्नार्थम चक्रम विक्रम सत्य तेजो बल सौर भी शांति पूरा पूरा सर जीवानंद सर जनानंद सर भव्यानंद सर गोकुलानंद सर राजानंद सर ग्राम नगर खेट करबट पट्टा पत्तानंद सम्मानंद सर्वानंदनम कुरु कुरु स्वाहा। यस् सुखम त्रिश्लोकेषु व्याधिवृषं वर्जितम् अभ्यं क्षय रोग शस्त्रेस्तु विदेते। श्री शांतिरस्तु शुभमस्तु जयोस्तु नित्यमारोग्यमस्तु। अस्माकं श्रावक श्रेष्ठ श्रीमती लीलाबाई जी श्रीमान महावीर प्रसाद जी श्रीमती ममता जी ललित जी श्रीमती अमिता जी रवि जी श्रीमती स्वाति जी राहुल जी श्रीमती सलोनी जी सारवी जी मीरा जी सर्वम जी रिया जी मयंक जी निवान जी समस्त हाट पीड़िया परिवार इंदौर निवासना उपस्थित समस्त श्रावण समस्त दिगंबर जैन समाज भवन समस्त शांति परिवार तुष्टिरस्तु तुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु दीर्घायुरस्तु कुल गोत्र धन्नानि सदा सन्तु सद्धर्म श्री बल आयु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु। ओम ह्रीं श्रीं क्रीं ऐं अरवस्यथनाथ विद्यान वृन्तानां ब्रह्म सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं अरवस्यथनाथ विद्यान वृन्तानां ब्रह्म सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं अरवस्यथनाथ विद्यान वृन्तानां ब्रह्म सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं अरवस्यथनाथ विद्यान वृन्तानां ब्रह्म सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं अरवस्यथनाथ विद्यान वृन्तानां ब्रह्म सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं अरवस्यथनाथ विद्यान वृन्तानां ब्रह्म सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं अरवस्यथनाथ विद्यान वृन्तानां ब्रह्म सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं अरवस्यथनाथ विद्यान वृन्तानां ब्रह्म सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं अरवस्यथनाथ विद्यान वृन्तानां ब्रह्म सर्व शांतिं कुरु कुरु स्वाहा। आयुर्बल्य सकल सुख फलदल्पं धीरं वीरं सुरक्षित कृत्यं शुद्धिं वृद्धिं समृद्धि प्रदुद्दुच्चै प्रतापं कान्तिं शांति समाधि वृतता जगमामुत्तमां शांतिधारा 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 सम्पूजकानां प्रतिपालकरं यतीन्द्र समान तपोधनानं देशस्य राष्ट्रपुरस्य राज्ञ करोतु शांति भगवत जिनेन्द्र करोतु शांति भगवत जिनेन्द्र करोतु शांति भगवत जिनेन्द्र। बोलो श्री शांतिनाथ मुनीश्वरनाथ भगवान की जय।